शीर्ष्णो समवर्तत पदभ्यां भूमिर्दिशिः श्रोता तथा लोकान् न कल्पयन्। नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ समानाय स्वाहा। नैवेद्यान्ते आचमनीयं प्रत्याचमनीयं शुद्धाचमनीयं जलं निवेदयामि। या फलनीर्या अफला अपुष्पा या सपुष्पिणी बृहस्पतिर्पुस्तास्ता न मुञ्चत गंहसा। इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सफला प्राप्तिर्भवेत् जन्मनि जन्मनि। हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेकयासि सदाधार पृथिवीं ध्यामते मां कस्मै देवाय हविषा विधेमः। कृताया पूजाया साद्गुण्यार्थे द्रव्यदक्षिणां निवेदयामि। अहं जगेन जगमय सन्ददेवास्तानि धर्माणि प्रथमान्यासन्ना तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवा। नानासुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्त गृहाण परमेश्वर। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परब्रह्मं तस्मै श्री गुरुवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमः।